परिगुच्छति शङ्करः ब्रह्मण्डाखिलकर्ता सृष्टिसारकारकः तमेव पूज्यते लोकरितमहरिष्णुसुरादिभिः नित्यं पठति देवस्य कर्तव्यं महेश्वराय अष्टज्ञानिरमत्यन्तो जायते मम शङ्कर ततः कायस्य महातज्ञ संशय सिन्धि शङ्कर हे महादेव उवाच कन्यासी कुता पुण्यासी पार्वती प्राणवल्लभे रहस्यापि हस्तन्त ततः पृच्छति परानने श्रीत्वं भावान् वहन्ते पुनस्तं परिपृच्छति गोपनीयं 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 तदत्मनः तदेव सिद्धिहानि स्यात् तस्मादवत्सना गोपयेत एतद् रहस्य परमं पुरुषस्य पुरायतमम् धनरत्नं धमानि च तुरङ्गमनदादिकमम् ददाति शरणादेव महामुख्यपुरायतमम् तदेह सम्प्रवक्ष्यामि शृणुष्टा महिताप्ये दोषमुनिरञ्जनो देवस्थितस्वर्गीधनार्थनान् संसारसागरतार कारणाय सदा नृणाय श्रीरङ्गादिकरूपेण त्रयोच्चम्बत्यो तिष्ठति ततो लोका महाभूमूढा विष्णुभक्तिविवर्जिताः निश्चयो नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जन निराकारो